ॐ श्रीपरमात्मने नमः अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्या सप्तमनाः पार्थयोगै युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानन्ते हम सविज्ञानम् इतवक्ष्याम् शेषतः यज्ञात्वाने हबु योन्यत् ज्ञातव्यम् अवशिष्यते मनुष्यानाम् सहस्रेषु कश्चित् यतति सिद्धये यता तमपि सिद्धानाम् कश्चिन्मा वेति तत्त्वतः भूमिरापो नलो वायु कम मनो बुद्धि अहंकारिन्ना प्रकृतिरष्ट अपरेयमित प्रकृतिविदि परंपरा जीवभूता महाबाहो ये थार्य जगत् योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरन् नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव कौन्तेय प्रभास्मी शशि सूर्यो प्रणवसर्वेदेशु शे पौरुषनुषु पुण्यो गंध पृथिव्या तेजस्ास्मीसो जीवन सर्वूतेशु तपस्ास्म तपस्विषु बीजमां बीज मं सर्वूता सनातनम बुद्धि बुद्धिर्मता तेजस्ते तेजस्वीनाहम बलम बलवता हम काम राग विवर्जित धर्म विरुद्धो भूतेषु कामोस्मि भरतर्षभ

परमव्ययम् दैवी एषा गुणमयी मम माया दुरद्यया मा ये प्रबध्यन्ते माया मेथान्तरन्ति ते न मां दुष्कृतिनो मूढाः प्रबध्यन्ते न राधमाः मायया प्रहृतज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आत्तो जिज्ञान जिज्ञानासुरर्ताप्ति न्या, ज्ञानी च भरदर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्त अहं स च मम प्रिया उदार उदारास्सर्व एवैते ज्ञानीत्वात्मैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमा गतिं जन्मनामन्ते ज्ञानवान् मां प्रबध्यते वासुदेवः सर्वमिति समाहात्मा सुदुर्लभः कामैस्तैर्तैर्हृतज्ञानाः प्रबध्यन्त्येन्त्य देवताः तन्तन्नियममास्ताय प्रकृत्या नियतास्त्वया

अन्तवत्तु फलन्तेषां तद्भवत्यल्पमे दशां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तव्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तः मा मामव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमायासमावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तु वेदन कश्चन इच्छात् ेषसमुद्दे द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं यान्ति परन्तपथं पापं येषां द्वन्द्वदं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहि मोहनिर्मुक् व्रता भजन्ते मां दृढ़व्रता जरा मरण मोक्षाय माश्रित्य मा यतन्ति ये ते ब्रह्म तत् विदुः विदु कृष्ण ते ब्रह्म तत् विदुः कृष्णम् अय अध्यात्मा अध्यात्मं कर्म चाखिलम्

ज्ञान विज्ञान योगो नाम सप्तमो अध्यायः ओम श्री परमात्मने नमः अथ षष्ठमो अध्यायः अक्षर ब्रह्म योगः अर्जुनो वाच किं तद् ब्रह्म किम् किं कर्म पुरुषोत्तम अधिभूतं किं प्रोक्तम् अतिदेव कि मुच्य से अयज्ञ ते, ते देशं मधुसूदन प्रयाण काले कत ज्ञेसी श्री श्रीभगवाच अक्षरं ब्रह्म परम सर्वध्यात्मच्य

स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यैयौ वापि स्मरन् भावं चचत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मा मे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति प्राप्तानुचिन्तयन् कविं पुराणमनुषासितारम् अनोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णन्तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरौ वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनो हृदि निरुध्य आस्तितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः दे, देहं सयादिपरमां गतिम् अनन्यचेतसा सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पात्र नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः सम परमांगताः सहस्रयुगपर्यन्तं अह सागश्रयुग पर्यंतम् अहा आह, अहर्यत ब्रह्मानो विदोऽहो रात्री देहो रात्रविदो जना हा अव्यक्ता व्यक्तये व्यक्तयस्तरवा प्रात्यर्यागमे प्रलीयन्ते तत्रैवा व्यक्त सम्यके भूत्वा भूत्वा प्रलीयते प्रात्यर्यागमे वशः पार्थ प्रभावत्यह हरागमे यस्स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोक्षर युक्युक्त इत्युक्तः तमाहु परमांगतिं यं प्राप्य <laughs> व्यक्तो व्यक्तात् सनातनः यस्स सर्वेषु भूतेषु नस्यत् सुन विनश्यति

नावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरदर्शभ अग्निर्ज्योतिरहशुक्लः षण्मासावुत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तता षण तत्र त्र चंद्रमस्योति योगी प्राप्य निवर्तते शुक्ल गति हेते जगत शाश्वते मते एक वृत्ति वर्तते पुनः नैते श्रुति पाप्त जानन योगी मुख्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव धानेषु पुण्यत् पुण्यफलं प्रतिष्ठां अद्येति तत्सर्वमिथो विदित्वा योगी परम स्थान मुपयति चाद्यम ओं तत् सत्तिति भगवत गीता अशो उपनिषशो ब्रह्म विद्याया योग शास्त्रे श्री कृष्ण अर्जुन संवादे अक्षर ब्रह्म योहो नाम अष्टमो अध्यायः ओम श्री परमात्मने नमः अथ नवमोध्ययः राजविद्या राजगुह्य योगः श्री भगवानुवाच इदन इदन्तु ते गुह्यतमं प्रवक्ष्याम्यन स्युये वे ज्ञान विज्ञान सहितं यज्ञात्वां मोक्षये शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् ्यक्षावगमन्धर्म्यं सुखं कर्तुमव्ययम् अश्रद्धाधाना पुरुषाः धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्युसंसारवक्मनि मया ततमिदं सर्वं जगतव्यक्तमूर्तिना मत्तानि सर्वभूतानि

भूतग्राममिमं कृत्स्नम् अवशं प्रकृतेर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् अशक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः श्रूयते सचराचरम् हेतुनानेन कौन्तेय जगत् विपरिवर्तते अवजानन्ति मामूढाः तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरं मोघाशामोघकर्माणः मोगा मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो माम् यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहङ्क्रतुर हैयज्ञः स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरहं हुतम् पिताह पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः रुक्सामयजुरेव च गतिर्भत्था प्रभुःसाक्षी निवासशरणं सुहृत् प्रभवप्रलयस्थानं निधानं बीजमव्ययम् तपां यहमहौ वर्षम् निगृह्णां युत्सृजामि च मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या मां सोमा सोमपा यज्ञैरिष्ट्वा स्वर्गतिम् प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तम् स्वर्गलोकौ विशालम् क्षीणे पुण्ये मर्त्यलोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतम् कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये च पर्युपासते

भोक्ता च प्रभुरेव च न तु मामभिजानंती तद्वेना तस्य वन्तिते दे, यान्ति देवव्रता देवान् पितृन्यान्ति पितरोव्रताः भूतानि यान्ति भूतेज्ज्याः यान्ति मद्याजिनोपि माम पत्रम पुष्पम फलं तोयम् यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत्करोषि यदस् यदश्नासि यज्जुहेषु तदासि यत् यत्तपस्यसि कौन्तेय तत्पुरुषमदर्पणम् शुभा शुभा पलैरेवं मोक्षसे कर्म बंधनैहि सन्यासयोग युक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः ये भजन्ति तु भक्त्या मयि ते तेषु चाप्यहम् सुधुराचार भजते मन भाग साधुरव समय सम्य व्यवसि तो क्षिप्रम भवि धर्मात्मा सश्वश्चातिगच्छति कौंतेय प्रति न मे भक्त प्रणश्य मां हि पातव्यपाश्रित्य येऽपि स्युपापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परमां गतिं किं पुनर्ब्रह्मणाः पुण्याः भक्ता राजश्रयस्तथा अनित्यमसुकल्लोकम् प्य भजस्व माम्मना भवभक्ताः मध्याची मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायणः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्यो नाम नवमोऽध्यायः